ॐ श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगयुज्यन्मदाश्रयः असंशयं समग्रमां यथा ज्ञास्यसि तु शृणु। ज्ञानन्तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यज्ञातमयम्यवशिष्यते। मनुष्याणां सहस्रेषु कच्चिद्यत्यतिसिद्धये यततामपि सिद्धानां कश्चिन्मावेति तत्त्वतः। भूमिरापनलो वायुः मनो बुद्धिरेव च अहङ्कार इत्ययं मे भिन्ना प्रकृतिरष्टधा। अपरेयामितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूता महाबाहो ययेद्यं धार्यते जगत् एतद्योनिनि भूतानि सर्वाण्येत्युपधारय। अहं कृष्णस्य जगतः प्रभवां परलयस्तथा मतं परतरं ज्ञानत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो। प्रणवः सर्ववेदेषु शब्दके पौरुषं नृषु पूष्ण्यो गन्धा पृथ्व्याञ्च तेजश्चामि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मा सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलं बलवताञ्चाहं कामरागविवर्जितं। धर्मविरुद्धो भूतेषु कामोऽस्मि भरतश्रव। क्षये चैव सात्विका भावा राजसास्तामसाक्षये। मत्त एवेति तन्विद्धि न तहं तेषु ते मयि। त्रिभिर्गुणमयैर्भार्वेरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी एषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेता तरन्ति ते। न मादृशनित्तिनो मूढा प्रपद्यन्ते नराधमा। माययापहृतज्ञानाम् आसुरं भावमाश्रिताः। चतुर्विद्या भजन्ते मां जनाः सकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानित्यर्थमहं स च मम प्रिया। उदारां सर्व एवेत्ते ज्ञानी तामेव ये मता। अस्तितं स हि युक्तात्मा मामेवानुत्तमा गतिम्। बहूनां जन्मनामन्ते ज्ञानवात्मा प्रपदते। वासुदेवाः सर्वमिति महात्मा सुदुर्लभः। कामैस्तैस्त्रैर्हर्षज्ञानां प्रपद्यते न देवता। तन्नियमास्ताय प्रकृता नियता स्वया। यो यो यान्यान्तनुभक्ता श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धा तामेव विद्याम्यहम्। स तया श्रद्धया युक्तस्त्याराधनभीयते लभते न तथा कामन् मयेव विहितान्। अवनन्तु फलं तेषां तद्भक्त्यल्पमेधसां। देवान्तदेव यतो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं भक्तिमापन्य
मनन्ते मां बुद्धयः परं भावमजानन्तो ममाव्ययनुत्तमं नाहं प्रकाशः सर्वस्य योगमायासमावृतः मूढोऽयं जानाति लोको मामजमव्यं वेदाहं समतीतानि वर्तमानपि चार्जुन भविष्यानि च भूतानि मां वेदन्न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषा त्वन्तगतं पाप जनान्या पुण्यकर्मणां ते निर्मुक्ता भजन्ते मां दृढवतः जराजन्ममोक्षाय मामाश्रितयतन्ति ये ते ब्रह्म तद्विन्दुं कृष्णमध्यात्मकर्म चाखिलं साधिभूतादिदेमात् साधियज्ञ च ये विदुः प्रयाणकालेऽपि च मान्ते बिन्दुर्युक्तचेतसः साधिभूतादिदेयं मां साधियज्ञ च ये विदुः प्रयाणकालेऽपि च मान्ते बिन्दुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरये नमः। हरये नमः। हरये नमः।